अयं शब्दः वर्तते महारजतः इति, तत्तु जगदीशेन चतुर्विधः एव नामरूपः इति स्वीकृतं। तस्मिन् यदि रूढयौगिकः इति न स्वीकृतं तदा महारजतः इति कस्मिन् अन्तर्भवति? योगे रूढ्याञ्च नाम यदा रूढ्या बुध्यते सः रूढो अन्तर्भवति, यदा योगेन अर्थः बुध्यते तदा योगे एव अन्तर्भवति। अतः तयोरेव पृथक् पृथक् तत्रैव अन्तर्भावः सम्भवे, पृथक् अन्यः प्रकारः मास्तु इति। रूढं नाम लक्षयति विभजते च, रूढं संकेतवन्नाम सैव संज्ञेति कीर्त्यते, नैमित्तिकी पारिभाषिक्यौपाधिक्यपि तद्भिदा। यन्नाम यादृशार्थे संकेतितमेव न तु यौगिकमपि तद्रूढम्। यत् नाम यादृशार्थे संकेतितमेव न तु यौगिकं, नाम यत्र योगः नास्ति किन्तु संकेतः एव वर्तते तत् रूढम् इति उच्यते। इदानीं संकेतितमेव इत्युक्तौ यादृशशब्दस्य यादृशार्थे, घटशब्दस्य अथवा गोशब्दस्य यादृशार्थे गोपदार्थे संकेतितमेव शक्तिः वर्तते, योगस्तु न वर्तते, तत् भवति रूढं। योगाभावे सति शक्तिमत्वं रूढं भवति। योगरूढं तु पङ्कजादिकं न तथा। इदानीं रूढिः कुत्र वर्तते? योगिके तु रूढिः नास्ति एव, तत्र क्लेशः नास्ति। परन्तु यत्र पङ्कजादिशब्दः योगरूढशब्दः अस्ति तत्र रूढिरपि अस्ति योगः अपि अस्ति। तस्मात् रूढलक्षणस्य तत्र अतिव्याप्तिप्रसङ्गः। तस्मात् किं कृतं? न तु यौगिकं, नाम योगाभावः तत्र निवेशितः। योगाभावे सति यत्र शक्तिः वर्तते तद्भवति रूढम्। रूढनामैव च संज्ञापदेन अभिलप्यते, न तु रूढादिपदवत् संज्ञापि नाम्नः अवान्तरभेदः, येन विभागव्याघातः स्यात्। तत्र कारिकायां सैव संज्ञेति कीर्त्यते इति उक्तं। सैव संज्ञा इति कीर्त्यते, सा रूढिरेव संज्ञा इति उच्यते। नाम संज्ञा इति यः व्यवहारः अस्ति सः न अतिरिक्तः कश्चन, किन्तु तादृशरूढेरेव बोधकः। न तु रूढादिवत् संज्ञापि नाम्नः अवान्तरभेदः, येन विभागव्याघातः स्यात् इति उक्त्वा तत्र संज्ञा नाम त्रिविधा, संज्ञायाः च त्रयः भेदाः, नैमित्तिकी, परिभाषिकी, औपाधिकी च इति। तत्र पाचकः, पाठकः इत्यादयस्तु न संज्ञाः संकेतशून्यत्वात्। एते पाचकः पाठकः इत्यादयस्तु न संज्ञाः। कुतः? तत्र संकेतशून्यत्वात् इति अयं विचारः पुनः अग्रे यदा आगच्छति तदा चिन्तयामः। इदानीं प्रसक्तविषयस्तु ये तु रूढस्य नाम्नः चतुर्विधत्वमाहुः तन्मतम् उपन्यस्यति। रूढनाम यद्वर्तते तस्यापि पुनः चातुर्विध्यमस्ति। रूढनाम्नः अपि पुनः चातुर्विध्यं केचन कथयन्ति, तन्मतम् उपन्यस्य इदानीं तस्य निराकरणम् अत्र क्रियते। जातिद्रव्यगुणस्पन्दैर्धर्मे संकेतवत्तया जातिशब्दादिभेदेन चातुर्विध्यं परे जगुः। अन्ये जाति द्रव्य गुण क्रिया एतैः धर्मैः संकेतवत्तया चातुर्विध्यं वदन्ति। एतादृश जातिमत्वेन नाम जाति द्रव्य गुण स्पन्दादि धर्मपुरस्कारेण तत्र शक्तिः गृहीता अस्ति। अतः एतादृशधर्मभेदेन तादृशधर्मवत्तया संकेतस्य ग्रहणात् तत्र चातुर्विध्यम् एतैः उच्यते। गोगवयादीनां गोत्वादिजात्या, पश्वाढ्यादीनां
लाङ्गूलादिना द्रव्येण धन्यपिशुनादीनां पुण्यद्वेषादिगुणेन तत्र क्रमेण गच्छामः। द्रव्यपुरस्कारेण आदौ जातिपुरस्कारेण गोगवयादिस्थले इदानीं गोत्वं जातिः गवयत्वं जातिः तादृशगोत्वगवयत्वादिजातिपुरस्कारेण गोः ज्ञानं भवति इति जातिपुरस्कारस्य उदाहरणं। द्वितीयमस्ति द्रव्यपुरस्कारेण, यथा पशुशब्दस्य कुत्र शक्तिः? लोमलाङ्गूलादिमति शक्तिः इति उच्यते। पशुशब्दस्य लाङ्गूलादिमति शक्तिः इति। अतः तादृशद्रव्यं तत्र प्रकारविधया भासते। इदानीं पशुशब्दस्य कुत्र शक्तिः इति गृहीतं? लाङ्गूलादिमति शक्तिः। तर्हि प्रकारविधया कः भासते? लाङ्गूलं भासते। तर्हि तादृशलाङ्गूलरूपद्रव्यप्रकारेण बोधः पशु आढ्यादीनाम्, आढ्यः नाम सम्पन्नः श्रीमान् इत्यर्थः, तस्य धनादिद्रव्यप्रकारेण, आढ्यः नाम धनेन आढ्यः धनवान् इत्यर्थः। तर्हि धनं तत्र प्रकारविधया भासते, धनं तत्र प्रकारविधया भासते इति स्वीक्रियते। अतः द्रव्यप्रकारेण अत्र शक्तिग्रहः भवति। तदुत्तरं गुणप्रकारेण कः अत्र गुणः विवक्षितः इत्युक्तौ पुण्यद्वेषादिगुणेन। यः धन्यः वर्तते सः कुतः नाम धन्यः? धन्यशब्दस्य इदानीं शक्तिः कथं गृहीता इत्युक्तौ पुण्यवत्तया। अयं पुण्यवान् अस्ति तस्मात् अयं धन्यः, नाम समीचीनकुले उत्पन्नः अथवा समीचीनप्रदेशे उत्पन्नः अस्ति, भारतदेशे उत्पन्नः अस्ति, तस्मात् अयं धन्यः अस्ति इति उच्यते। तत्र तादृशभारतदेशे उत्पत्त्यर्थं तादृशधन्यताप्राप्तौ किं तत्र हेतुः? पुण्यमेव हेतुः। अतः पुण्यवान् धन्यः इति धन्यशब्दस्य पुण्यवत्तया यस्मात् तत्र सङ्केतः गृहीतः वर्तते, तस्मादपि तत्र द्रव्यं तत्र प्रकारविधया भासते इति स्वीक्रियते। द्वितीयं चलचपलादीनाञ्च शब्दानां, चल चपल इत्यादि या क्रिया वर्तते तादृशक्रियाप्रकारेणापि किं तत्र शक्तिग्रहः भवति। चलशब्दस्य चपलशब्दस्य शक्तिः कथं गृहीता? कर्मप्रकारेण गृहीतः अस्ति। कर्मवान् चलः इति, यः चलति सः चलः इति कर्मणावच्छिन्न शक्तिमत्वात् चातुर्विध्यमेव रूढानाम् इत्येवं रीत्या चातुर्विध्यं पदानां गृहीतं। यदुक्तं दण्ड्याचार्यैः शब्देरेव प्रतीयन्ते जातिद्रव्यगुणक्रियाः चातुर्विध्यात् अमीशान्तो शब्द उक्तश्चतुर्विधः इति दण्ड्याचार्यैः उक्तम्। शब्दैः एव प्रतीयन्ते के? जातिद्रव्यगुणक्रियाः। अतः शब्दानां किमुक्तं? चातुर्विध्यम्। अमीशाम्, एतेषां शब्दानां चातुर्विध्यम्। अतः तादृश जातिद्रव्यगुणक्रियाणां यस्मात् चातुर्विध्यं, तस्मादेव तद्बोधक नाम तादृशधर्मपुरस्कारेण बोधकस्य शब्दस्यापि इदानीं चातुर्विध्यम् इति। इदम् अयुक्तम्, अस्य इदानीं खण्डनं क्रियते। कुतः इति चेत् एवं रीत्या भवता जातिद्रव्यगुणक्रियाप्रकारेण शक्तिग्रहः यस्य भवति तदेव नाम इति नाम्नः यदि चातुर्विध्यम् उच्यते चेत् अन्येषां सङ्ग्रहः न भवति। कस्य सङ्ग्रहः? तदेतत् जडमूकमूर्खादीनाम् अन्यशून्यादीनाञ्च शब्दानाम् अपरिग्रहापत्या परित्यक्तम् अस्माभिः। ग्रन्थकारः वदति एतत् एवं रीत्या अस्माभिः चातुर्विध्यं नोक्तं। कुतः इत्युक्तौ जडं यदस्ति तादृशजडपदार्थः इत्युक्तौ कः भवति? चेष्टारहितः जडपदार्थः। चेष्टारहितः इति जडपदार्थः कथं गृहीतः? चेष्टाभाववत्वेन गृहीतः। जडपदार्थः कथं गृहीतः? तर्हि चेष्टाभावः तत्र प्रकारविधया भासते।
जातिः वा द्रव्यं वा गुणः वा क्रिया वा प्रकारविधया भासते वा तत्र न, किन्तु अभावः भासते। अतः तादृश अभावप्रकारेण यस्य पदस्य शक्तिः गृहीता अस्ति, तादृशचेष्टाभावप्रकारेण यस्य पदस्य इदानीं शक्तिः गृहीता अस्ति, तस्य सङ्ग्रहः न स्यात्, तस्य सङ्ग्रहः न स्यात्। एवं मूकः, मूकः नाम किं? वाक् विदुरः, यः वचसा नाम यस्य इदानीं वाक् नास्ति, तादृश पुरुषः एव इदानीं मूकः इति उच्यते। तर्हि तत्रापि अभावः एव प्रकारविधया भासते, वाक्विदुरः एव सः भवति इति कृत्वा। एवं मूर्खः, मूर्खः इत्युक्तौ विद्याशून्यः, ज्ञानशून्यः तथा च विद्याशून्यः। तर्हि विद्याशून्यः मूर्खः भवति इति कृत्वा विद्याभावः तत्र प्रकारविधया भासते। मूर्खशब्देन इदानीं यदा शक्तिग्रहः भवति तत्रापि प्रकारविधया विद्याभावः तत्र भासते। अन्यशब्दस्य कुत्र शक्तिः? पूर्वेद्युः उक्तं मया, अन्यशब्दस्य कुत्र शक्तिः? अतः भेदवती शक्तिः यस्माद् वर्तते तस्माद् भेदः तत्र प्रकारविधया भासते इति कृत्वा भेदः अपि एतेषु चतुर्षु नान्तर्भवति। तथा च शून्यशब्दः, शून्यशब्दस्य कः अर्थः? नाम अत्यन्ताभाववान्। शून्यशब्दस्य कः अर्थः? अत्यन्ताभाववान्। नाम अन्यः इत्युक्तौ भेदवान् इत्यर्थः, शून्यः इत्युक्तौ अत्यन्ताभाववान्। अतः अत्यन्ताभावः तत्र प्रकारविधया भासते। अतः शून्यशब्दस्यापि शक्तिग्रहः न स्यात्, तथा च एतादृश नामपदेन तस्य परिग्रहः न स्यात्। अतः जडमूकमूर्खादीनाम् अन्यशून्यादीनां च शब्दानाम् अपरिग्रहापत्या परित्यक्तम् अस्माभिः। तस्य अपरिग्रहप्रसङ्गः इति कृत्वा परित्यक्तम्। नैमित्तिकसंज्ञां लक्षयति। तत्र पूर्वं यत् चातुर्विध्यं स्वेन उक्तं तत्र इदानीं त्रैविध्यमुक्तं, क्षम्यतां, चातुर्विध्यं न त्रैविध्यमुक्तं, नैमित्तिकी, परिभाषिकी, औपाधिकी इति। तत्र नैमित्तिकी या संज्ञा ताम् इदानीम् उपपादयति। जात्यवच्छिन्नसङ्केतवती नैमित्तिकी मता जातिमात्रे हि सङ्केतात् व्यक्तेर्भानं सुदुष्करम् इति। जात्यवच्छिन्नसङ्केतवती नैमित्तिकी मता। यन्नाम जात्यवच्छिन्नसङ्केतवत् सा नैमित्तिकी संज्ञा, यथा गौः चैत्र इत्यादिः। जात्यवच्छिन्नसङ्केतवत् सा नैमित्तिकी भवति, नाम जातिविशिष्टे सङ्केतः वर्तते। नैयायिकमते शक्तिः कुत्र? गोपदस्य गोत्वविशिष्टे शक्तिः न। शास्त्रादिमत् पदार्थः विशेषविधया भासते, तत्र प्रकारविधया जातिः, गोत्वजातिः एव भासते। अतः गोत्वविशिष्टे शक्तिः। तत्र गोपदेन शास्त्रादिमत् न बुध्यते किल। अतः शास्त्रादिमत्वेन रूपेण तस्य बोधः नास्ति, किन्तु गोत्वेनैव गोशब्दात् बोधः भवति। किं जातम्? सत्यं, शास्त्रादिमति शक्तिः अस्ति, शास्त्रादिमति एव शक्तिः, किन्तु शास्त्रादिमत् या गौः अस्ति तथा सा जातिविशिष्टा एव भवति, नाम जातिविशिष्ट तादृशगविशक्तिः इति। एवं गोत्वविशिष्टे शक्तिः, घटत्वविशिष्टे शक्तिः यथा तथा गोत्वविशिष्टे शक्तिः इत्येव। कम्बुग्रीवादिमति शक्तिः इत्युच्यते तत्रापि। नाम घटः नाम किमिति वक्तव्यं चेत् घटः नाम किं घटः इत्येव वदन्ति अन्ये चेत्, परन्तु शास्त्रकाराः तस्य किञ्चित् बोधनं कर्तव्यमिति कृत्वा कम्बुग्रीवादिमान् इति उच्यते। कम्बु इत्युक्तौ यः स्थूलभागः भवति, ग्रीवा इत्युक्तौ कण्ठः यस्य भवति, अतः तादृश कम्बु ग्रीवा यस्य वर्तते इति। तद्वदेव सास्ना यस्य वर्तते सा गौः इति, तत्र गोशब्दस्य बोधनार्थं तत्र सास्नादिमति इति उच्यते। परन्तु शक्तिः कुत्र? तादृशजातिविशिष्टे एव शक्तिः। सास्नादिमतिशक्तिः इति स्वीक्रियते चेत् गौरवं भवति। शक्यतावच्छेदकं किं? सास्ना।
ततः शक्यतावच्छेदकं नाना भवति। सास्ना, शृङ्गं, लाङ्गूलं, रोमः इत्यादिकं सर्वमपि किं भवति, शक्यतावच्छेदकं भवति। अतः एतेषु सर्वेषु पदार्थेषु शक्यतावच्छेदकत्वकल्पने गौरवं स्यात्। अतः किं क्रियते लाघवसम्पादनार्थं, गोत्वविशिष्टे शक्तिः। अतः शक्या भवति गौः, शक्यता गवि, शक्यतावच्छेदकं किं, गोत्वं एका एव जातिः इति कृत्वा शक्यतावच्छेदकलाघवमस्ति। शक्यतावच्छेदकम् एकमेव इति कृत्वा लाघवं भवति। तस्मात् गोत्वविशिष्टे शक्तिः स्वीक्रियते। एवञ्च जात्यवच्छिन्नसङ्केतवती सा नैमित्तिकी संज्ञा। यथा गोचैत्रादेः, सा हि गोत्वचैत्रत्वादिजात्यवच्छिन्नमेव गवादिकम् अभिधत्ते, न तु गोत्वादिजातिमात्रम्। गोपदं गोत्वविशिष्टगां बोधयति। गोत्वचैत्रत्वादिजात्यवच्छिन्नं, जात्यवच्छिन्नं नाम जातिविशिष्टं। तर्हि गोत्वजातिविशिष्टस्यैव बोधः, गोत्वजातिविशिष्टस्यैव बोधः तत्र भवति। चैत्रत्वजातिविशिष्टस्यैव तत्र बोधः भवति। अतः गोत्वचैत्रत्वादिजात्यवच्छिन्ने एव गवादिकम् अभिधत्ते, अवच्छिन्नमेव अभिधत्ते, न तु गोत्वादिजातिमात्रं। जातिमात्रे शक्तिः नास्ति। मीमांसकैः जातौ शक्तिः स्वीकृता अस्ति, गोत्वे शक्तिः स्वीकृता अस्ति। तदर्थं तन्मतनिराकरणार्थम् इदं वाक्यं प्रयुक्तं, गोत्वादिजातिमात्रं न इति। गोपदं गोत्वे सङ्केतितम् इत्याकारकग्रहात् गामानय इत्यादौ गोत्वादिना गवादेः अन्वयानुभव अनुपपत्तेः। गोपदं गोत्वे सङ्केतितम् इत्याकारकग्रहः वर्तते, शक्तिग्रहः। अयं शक्तेः शक्तिग्रहस्य आकारः अयं। गोपदं गोत्वे शक्तम् इति शक्तिग्रहः भवति। तादृशशक्तिग्रहात् गामानय इत्यादौ गोत्वादिना गवादेः अन्वयानुभवानुपपत्तेः। यदि गोत्वे शक्तिः स्वीक्रियेत तर्हि किं भवति, गोपदं गोत्वे शक्तम् इति गोत्वे शक्तिग्रहः गृहीतः। गोपदस्य कुत्र शक्तिः गृहीता, गोत्वे। तर्हि गाम् आनय इति यदा उच्यते तदा गोपदेन कस्य बोधः भवति, गोत्वस्य बोधः। तत्र च आनयनं बाधितं। गोत्वम् आनेतुं न शक्यते, गोत्वं जातिः तद् आनेतुं न शक्यते। गौः एव आनेतुं शक्यते, गोत्वम् आनेतुं न शक्यते। अमूर्तत्वात् तस्य मूर्तपदार्थस्यैव आनयनं सम्भवति, अमूर्तपदार्थस्य गोत्वस्य आनयनं तत्र न सम्भवति। अतः आनयनस्य तत्र बाधितत्वात् तादृशगवादेः अन्वयानुभव अनुपपत्तेः। एकशक्तत्वग्रहस्य अन्यानुभवकत्वे अतिप्रसङ्गात्। एकशक्तत्वग्रहस्य अन्यानुभावकत्वे, इदानीं एकत्रैव शक्तिः यदि स्वीक्रियते चेत्, इदानीं व्यक्तौ शक्तिः स्वीक्रियते, अस्तु जातौ शक्तिः मास्तु, गोव्यक्तौ शक्तिः भवतु, गोत्वविशिष्टे गवी कुतः शक्तिः स्वीक्रियते इति चेत् तत्र उच्यते, यदि व्यक्तौ शक्तिः स्वीक्रियते चेत्, इदानीं पिता पुत्रं बोधयति, पुस्तकपदम् एतत् पुस्तकं बोधयति, पुस्तकपदम् एतत् पुस्तकं बोधयति इति पिता पुत्रं बोधयति। यदा तत्र एवं बोधयति तदा बालेन पुस्तकशब्दस्य शक्तिः कुत्र गृहीता, एतत् पुस्तके, तत्र न दर्शनीयम्, एतत् पुस्तके गृहीतमस्ति तेन। पुस्तकशब्दस्य शक्तिः कुत्र गृहीता, एवं दर्शनीयम्, एतत् पुस्तके गृहीतमस्ति। इदानीम् अहं वदामि तत्पुस्तके तेन पुस्तकशब्दस्य शक्तिः न गृहीता खलु, तत्पुस्तके तेन शक्तिः तत्र न गृहीता। अतः यत्र शक्तिः गृहीता, पुस्तकमानय इत्युक्तौ सः किं करोति, तदेव पुस्तकं सः आनयेत्, इदमेव पुस्तकं सः आनयेत्, पुस्तकान्तरं नानयेत्। इदानीं सः तत्र उपविष्टः अस्ति, इदानीं नूतनतया यः वटुः उपनीतः अस्ति, बालः अस्ति,
सः सन्ध्यां कर्तुं स्वगृहे विद्यमानसन्ध्यापात्रमेव सर्वदा सः उपयुङ्क्ते। तस्मात् सन्ध्यापात्रं गृहीत्वा सन्ध्यां कुरु इत्युक्तौ तदेव पात्रं गृह्णाति। यदा ग्रामान्तरं गच्छति, क्वचित् क्षेत्रे गतः अस्ति, तत्र पिता वदति सन्ध्यां कुरु इत्युक्तौ सः वदति सन्ध्यापात्रं नास्ति, कथं सन्ध्यां करोमि इति। तत्र पार्श्वे एव तस्य सन्ध्यापात्रं तत्र दृश्यते, अन्येषां तत्र पात्राणि तत्र वर्तन्ते, तथापि सः सन्ध्यापात्रं नास्ति इति वदति। कुतः इत्युक्तौ सन्ध्यापात्रमित्युक्तौ मद्गृहे मया मम उपनयनकाले यद् रजतस्य मम पित्रा दत्तमासीत् तदेव सन्ध्यापात्रम्, अन्यदीयम् अन्यत्र विद्यमानं सन्ध्यापात्रम् इति तस्य किं नास्ति, शक्तिग्रहः नास्ति। तदा पिता किं करोति, भो अत्र अस्ति किल सन्ध्यापात्रम्, इदं स्वीकृत्य कुरु इति बोधयति। तदा तस्य भूयो दर्शनेन पुनः पुनः तादृशदर्शनेन तत्र किं भवति, ओहो सन्ध्यापात्रं नाम मम गृहे विद्यमानपात्रमेव न, सन्ध्यां कर्तुं योग्यं यद्यत् पात्रं तत्सर्वमपि सन्ध्यापात्रशब्दवाच्यम् इति गृह्णाति खलु। अतः यदि भवता उक्तरीत्या एकत्रैव व्यक्तौ एव शक्तिः चेत् तामेव व्यक्तिं सर्वदा गृह्णीयात्। अतः व्यक्तौ शक्तिः चेत् अयं क्लेशः, अन्यव्यक्तिविषयकबोधः न स्यात्, अन्यव्यक्तिविषयकबोधः न स्यात्। तदर्थं किं कृतं, जातिविशिष्टव्यक्तौ शक्तिः इति उक्तम्। अतः सन्ध्यापात्रत्वं यत्र यत्र वर्तते तत्र सर्वत्रापि सन्ध्यापात्रशब्दस्य शक्तिः वर्तते इति सः गृहीतवान् इदानीम्। अतः यदा कदापि तस्य प्रवृत्तिः भवति, अन्यस्य सन्ध्यापात्रं गृहीत्वा सन्ध्यावन्दने तस्य प्रवृत्तिः भवति, समीचीनश्चेत् अन्यस्य न गृह्णाति। अन्यथा तु अन्यस्य वस्त्रम्, अन्यस्य सन्ध्यापात्रम्, अन्यस्य सर्वं स्वीकरोति। यत्र सन्ध्यापात्रत्वं गृहीतं, यत्र सन्ध्यापात्रत्वजातिः तत्र गृहीता, तादृशसन्ध्यापात्रं गृहीत्वा सः सन्ध्यां कुरुते। अतः जातिविशिष्टव्यक्तौ शक्तिस्वीकारे अयं लाभः वर्तते। जातौ जातिविशिष्टव्यक्तौ शक्तिः, नापि जातौ नापि व्यक्तौ। न व्यक्तिः जाति शक्तिः अपि तथैव गृहीता अस्ति, गोपालकत्वविशिष्टम् आनय इति। अतः गोपालकत्वविशिष्टः एव तत्र बुध्यते। केवलं तत्र चैत्रव्यक्तिः यः गोपालकः सः चैत्रव्यक्तिः सोऽपि न, अथवा गोपालनम् इति यः धर्मः भासते तादृशधर्मः अपि अत्र न स्वीक्रियते, किन्तु गोपालकत्वविशिष्टव्यक्तिः यः यः गोपालकत्वविशिष्टः तत्र सर्वत्रापि गोपालशब्दस्य तेन शक्तिः गृहीता अस्ति। भवतां नाम ऋषिशर्मा, न गोपालः इति तु नास्ति किल। तर्हि धैर्येण वक्तुं शक्यते। न मां गोपालक इति वदन्ति इति सः मां भर्त्सयेत् कदाचित् तस्मात्। नामनि तत्र तस्मिन् शरीरे विवेकानन्द इति संज्ञा अस्ति खलु। तर्हि विवेकानन्दत्वविशिष्टे शक्तिः, विवेकानन्दत्वं जातिः। इदानीं यः इदानीं विवेकानन्दः इति मास्तु, रामः यः वर्तते, एकवचनप्रयोगे अस्माकं मनः न भवति, महान्तं पुरुषं। रामः यः अस्ति सः अस्मदीयः, एकवचनेन प्रयोक्तुं शक्यते। रामः यः अस्ति तस्य बाल्ये अन्यत् शरीरमासीत्, यौवने अन्यत् शरीरं, वार्धक्ये अन्यत् शरीरम्। इदानीं कदाचित् किं भवति, दर्पणस्य पुरतः तिष्ठति, दर्पणस्य पुरतः स्थित्वा अरे मम कचाः श्वेताः जाताः, वृद्धः जातः भो अहम् इति पश्यति। किम् अकस्मात् वृद्धः जातो वा अयं? प्रत्यहं तस्य वार्धक्यं भवति, प्रत्यहं तस्य शरीरं नश्यति, प्रत्यहं तस्य शरीरं नष्टमिति कृत्वा कदाचित् तेन अनुभूयते, एकस्मिन् दिने कदाचित् दर्पणस्य पुरतः अनुभूयते, हे शनैः शनैः अत्र श्वेतकचाः आरब्धः इति दर्पणे दृष्ट्वा अयं मन्यते। तद् अकस्मात् नागतं, दिने दिने आगतं, तेन प्रतिक्षणं शरीरं भिद्यते, प्रतिक्षणं शरीरं भिद्यते। अतः भवान् यः उत्पन्नः अस्ति किल, सैव न इदानीं भवान्,
बहु परिवर्तनं भूत्वा प्रत्यहं तत्र नाशेन पुनः पुनः उत्पत्त्या च शरीरान्तरमेव इदानीम् उत्पद्यते। तर्हि तादृश अनेकशरीराणि यानि वर्तन्ते तादृश अनेकशरीरेषु रामत्वम् इति एकः जातिः अस्ति। एकः रामः एकः एव अस्ति, कथं तत्र रामत्वं? चैत्रः एकः एव अस्ति, कथं तत्र चैत्रत्वम् इत्युक्तौ चैत्र इति संज्ञां तस्य शरीरस्य संज्ञा खलु, चैत्र इति संज्ञा तत् शरीरस्यैव। यतोहि जन्मान्तरे तस्य चैत्र इति नाम नासीत्, जन्मान्तरे यत् शरीरमासीत् तत्र अन्यदेव तस्य नाम आसीत्। अतः चैत्रत्वं जातिः कुतः इत्युक्तौ एतादृश अनेकशरीरेषु विद्यमान एका जातिः चैत्रत्वजातिः। अतः विवेकानन्दम् आनय इत्युक्तौ विवेकानन्दत्वजातिविशिष्टे एव शक्तिः। अतः तत्रापि सर्वत्र एवं रीत्या जातिविशिष्टे शक्तिः इति युज्यते। अतः एकशक्तत्वग्रहस्य अन्यानुभावकत्वे अतिप्रसङ्गात् एकस्मिन् शक्तत्वग्रहः अस्ति चेदपि अन्यानुभवः तत्र यस्मात् भवितुमर्हति। ननु गामानय इत्यादौ गोत्वादिकर्मताकत्वेनैव आनेनादेः अन्वयधीः गोत्वादिशक्तत्वेन पदज्ञानस्य गोत्वाद्यन्वयबुद्धिं प्रत्येव हेतुत्वात्। गामानय इत्यस्मिन् स्थले गोत्वादिकर्मताकत्वेनैव अनेनादेः अन्वयधीः। अन्वयबोधः कथं भवति? तत्र गोशब्दस्य पूर्वपक्षिणां शङ्का अस्ति मीमांसकानां भट्टानां। तत्र गोशब्दस्य गोत्वे शक्तिः, गोशब्दस्य गोत्वे शक्तिः। तर्हि गाम् इत्यत्र गोपदोत्तरद्वितीयया कर्मत्वं बुध्यते। तादृशगोत्वादिकर्मताकत्वेन गोत्वनिष्ठकर्मताकत्वेन अन्वयः तत्र भवति आनयने। अतः गोकर्मकम् आनयनम् इति उच्यते। तर्हि गोत्वादिकर्मताकत्वेनैव आनयनादेः अन्वयधीः गोत्वादिशक्तत्वेन पदज्ञानस्य गोत्वाद्यन्वयबुद्धिं प्रत्येव हेतुत्वात्। अतः गोत्वे गोपदस्य शक्तिः यस्माद् वर्तते तादृशशक्तिग्रहेण तादृशः शब्दबोधः जायते। किञ्चित् प्रमेयं निरूपयामि, सम्यक् अवधार्यताम्। मीमांसकैः जातौ शक्तिः स्वीक्रियते। कुतः तेषां तथा आग्रहः? जातौ शक्तिः अपेक्षते इति कुतः आग्रहः इति चेत् तत्र काचन युक्तिः अस्ति तेषां। जातौ शक्तिस्वीकार्ये तेषां काचन युक्तिः अस्ति। का सा युक्तिः इत्युक्तौ मीमांसकस्य किं कार्यं, किं कर्तुं सः प्रवृत्तः अस्ति? सम्यक्, वेदानां प्रामाण्यं व्यवस्थापयितुं सः प्रवृत्तः अस्ति। अतः वेदप्रामाण्यव्यवस्थापने एव तस्य दृष्टिः अस्ति। नैयायिकस्य कुत्र दृष्टिः? सर्वत्र लाघवसम्पादने दृष्टिः भवति। यथा लाघवेन सर्वम् उपपादयितुं शक्यते, युक्त्या लाघवं यथा सम्पादयितुं शक्यते, तथा दृष्टिः नैयायिकस्य भवति। व्यक्तौ शक्तिः स्वीक्रियते चेत् प्रत्येकव्यक्तौ शक्तिज्ञानं चेत् बहु गौरवं भवति। अतः लाघवं कुत्र? जातिविशिष्टे शक्तिः इति तादृशजातिमत्वेन अनुगमः क्रियते चेत् लाघवम् इति नैयायिकस्य। परन्तु मीमांसकः यः अस्ति आगमप्रवणः सः, अतः वेदस्य प्रामाण्यं व्यवस्थापयितुं सः प्रवृत्तः अस्ति। तस्य मते शब्दः यदि अनित्यः स्यात् तर्हि श्रुतौ नाम वेदे विद्यमानशब्दाः अस्माभिः प्रयुज्यमानशब्दाः भिन्नाः वा एकः एव वा? इदानीम् अग्निमीळे इत्यत्र अग्निशब्दः यः अस्ति, अस्माकं महानसे या अस्माकं माता अस्ति सा अग्निशब्दं प्रयुङ्क्ते, तादृश अग्निशब्दस्य वेदे विद्यमान अग्निशब्दस्य च भेदः अस्ति वा? नास्ति। सैव अग्निशब्दः, वेदे विद्यमान अग्निशब्दः एव तदेव माता महानसे अग्निशब्दं प्रयुङ्क्ते। अतः शब्दे तु भेदः नास्ति। अतः अस्माभिः प्रयुज्यमानः यः शब्दः घटशब्दो वा पटशब्दो वा अग्निशब्दो वा, सः यदि अनित्यः स्यात् तर्हि वेदे विद्यमानशब्दाः अपि अनित्याः। तर्हि वेदः अनित्यः स्यात्। वेदः यदि अनित्यश्चेत् तर्हि केनचित् प्रणीतः नाम उत्पन्नः इति वक्तव्यं। केनचित् प्रयुक्तः, केनचित् प्रणीतः इति। यदि केनचित् प्रणीतं चेत्, केनचित् यदि रचितं चेत्,
किं भवति तत् अप्रमाणं भवति कुतः पुरुषस्य दोषवशात् पुरुषदोषायत्तदोषाः वेदे अपि भवन्ति इति कृत्वा वेदः अपि किं स्यात् अप्रमाणं स्यात् अतः मीमांसकैः का व्यवस्था कृता शब्दः नित्यः वेदस्य नित्यत्वसम्पादनार्थं वेदस्य अपौरुषेयत्वसम्पादनार्थं तैः शब्दस्य नित्यत्वं व्यवस्थापितं शब्दः नित्यः एव तर्हि सर्वदा कुतः न श्रूयते इति चेत् ध्वनिः तत्र अभिव्यञ्जकः अतः ध्वन्या शब्दः अभिव्यज्यते इति काचन व्यवस्था तैः कल्पिता तर्हि शब्दः नित्यः जातः शब्दः नित्यः सत्यम् इदानीं वेदे इदानीं केचन पुरुषाः तत्र उच्यन्ते अथवा कश्चन पदं किञ्चित् प्रयुक्तं तद्वाच्यः यः अर्थः अस्ति अग्निशब्दः यः अस्ति अग्निशब्दवाच्यः यः अर्थः अस्ति तत्र सम्बन्धः कः वाच्यवाचकभावसम्बन्धः सः सम्बन्धः अपि नित्यः अस्ति तत्र वाच्यः यः अग्निः सः यदि अनित्यः स्यात् तर्हि अनित्यवाचकः शब्दः अपि अनित्यः स्यात् अनित्यवाचकः शब्दः अपि अनित्यः स्यात् अतः किं कृतं तेन इत्युक्तौ अग्निशब्दस्य वाच्यः न अग्निः किन्तु अग्नित्वजातिः अग्नित्वजातिः नित्या वा अनित्या वा नित्या अतः अग्नित्वजातिः नित्या अतः वाच्यस्यापि नित्यत्वं वाचकस्यापि नित्यत्वं वाच्यस्यापि नित्यत्वं वाचकस्यापि नित्यत्वं तयोः सम्बन्धः यदि अनित्यश्चेदपि कदाचित् तस्य अनित्यत्वम् आपद्येत अतः तयोः सम्बन्धः यः वाच्यवाचकभावसम्बन्धः सा सम्बन्धः अपि नित्यः अतः शब्दस्य नित्यत्वं सिद्धं शब्दवाच्यः यदि व्यक्तिः स्यात् वाच्या यदि व्यक्तिः स्यात् तर्हि तस्य अनित्यत्वापत्तिः इति कृत्वा शब्दवाच्या न व्यक्तिः किन्तु जातिः एव किन्तु जातिः एव अतः जातिः नित्या इति कृत्वा वाच्यस्यापि नित्यत्वं तत्सम्बन्धस्यापि नित्यत्वम् इदानीं सर्वेषां नित्यत्वात् वेदः नित्यः जातः वेदस्य नित्यत्वे सिद्धे तस्य वेदस्य प्रामाण्यं सिद्धं वेदः प्रमाणम् अपौरुषेयत्वात् नित्यत्वात् इति कृत्वा वेदप्रामाण्यं व्यवस्थापयितुम् अयं यः मीमांसकः अस्ति सः सर्वस्यापि नित्यत्वं व्यवस्थाप्य काचन व्यवस्थां कल्पितवान् अतः जातौ शक्तिः तेन तत्र अङ्गीकृता वर्तते जातौ शक्तिः अङ्गीकृता व्यक्तिः व्यक्तिः इति उच्यते किल व्यक्तिशब्दस्य कः अर्थः घटत्वविशिष्टघटः घटशब्दस्य घटव्यक्तौ शक्तिः इति उच्यते तर्हि व्यक्तिः नाम किं व्यज्यते अभिव्यज्यते इति व्यक्तिः नाम घटरूपव्यक्त्या घटत्वम् अभिव्यज्यते घटत्वं कुत्र अस्ति सर्वत्र अस्ति परन्तु कया अभिव्यज्यते एतादृशकम्बुग्रीवादिमत्पदार्थः या घटव्यक्तिः अस्ति तादृशघटव्यक्त्या एव घटत्वम् अभिव्यज्यते अतः तादृशघटत्वजातौ शक्तिः इति मीमांसकैः उक्तम् सुभर्तकर्मत्वादौ स्वाश्रयवृत्तित्वसम्बन्धेनैव प्रकृत्यर्थस्य गोत्वादेः साकाङ्क्षत्वात् तथा सति अयं दोषः कथं परिह्रियते जातो शक्तिः स्वीकृता जातो शक्तिस्वीकारे गामानय इत्युक्तौ गोत्वस्य आनयनं तु न सम्भवति गामानय इत्युक्तौ गोत्वस्य आनयनं न सम्भवति कुतः आनयनकर्मत्वं गोत्वे बाधितम् आनयनकर्मत्वं बाधितम् इति चेत् तत्र वदति गोत्वस्य कर्मत्वे निष्ठत्वसम्बन्धेन अन्वयः न भवति किन्तु स्वाश्रयवृत्तित्वसम्बन्धेन अन्वयः गोत्वस्य केन सम्बन्धेन अन्वयः स्वं गोत्वं स्वाश्रयः भवति गौः तद्वृत्तित्वं कर्मत्वे तद्निरूपितवृत्तित्वं कुत्र कर्मत्वे अतः केवलवृत्तित्वसम्बन्धेन नाम निष्ठत्वसम्बन्धेन अन्वयः नास्ति यदि निष्ठत्वसम्बन्धेन अन्वयः स्यात् तर्हि गोत्वनिष्ठकर्मत्वं बाधितम् इति भवता आपादयितुं शक्यते परन्तु गोत्वे कर्मत्वं कदा बाधितं स्यात् यदि आश्रयत्वसम्बन्धेन अथवा वृत्तित्वसम्बन्धेन अन्वयः यदि उच्यते चेत् तदा बाधितं स्यात् परन्तु स्वाश्रयवृत्तित्वरूपपरम्परासम्बन्धेन
गोत्वे कर्मत्वमस्ति स्वाश्रयवृत्तित्वसम्बन्धेन गोत्वस्य कर्मत्वे अन्वयः सम्भवति अतः तदेव उक्तं सुबर्थकर्मत्वादौ स्वाश्रयवृत्तित्वसम्बन्धेनैव प्रकृत्यर्थस्य गोत्वादेः साकाङ्क्षत्वात् प्रकृत्यर्थस्य गोत्वादेः साकाङ्क्षत्वात् गवादिकर्मताकत्वेन बोधस्तु उत्तरकालम् आक्षेपात् ओहो भवता गोत्वप्रकारक कर्मत्वविशेष्यकः बोधः उपपादितः गाम् इत्यनेन गोत्वप्रकारक कर्मत्वविशेष्यकबोधः परन्तु अनुभवः अस्माकं कथमस्ति गोप्रकारककर्मत्वविशेष्यकः अस्ति जातिप्रकारककर्मत्वविशेष्यकबोधः अस्माकं नानुभाविकः कथमत्र भवता इदम् उपपादितम् इति चेत् सः यः बोधः अस्ति सः पार्ष्ठिकः सः बोधः पार्ष्ठिकः नाम अनन्तरं जायते आक्षेपात् जायते गोत्वस्य कर्मत्वे निष्ठत्वसम्बन्धेन अन्वयान्यथानुपपत्य गौः आक्षिप्यते अतः गोः तत्र कर्मत्वे अन्वयः किं भवति पश्चात् भवति प्राथमिकबोधवेलायां प्राथमिकबोधः इत्युक्तौ प्रथमतः यः बोधः भवति सः प्राथमिकबोधः इत्युक्तौ यदा वाक्यं शृणोति झटिति तत्र कीदृशबोधः जायते कर्मत्वे कस्य अन्वयः भवति गोत्वस्यैव अन्वयः भवति स्वाश्रयवृत्तित्वसम्बन्धेन तदुत्तरम् आक्षेपात् गोः उपस्थितिः भवति तदा गोपदार्थस्य कर्मत्वे अन्वयः भवति गवादिकर्मताकत्वेन बोधस्तु उत्तरकालम् आक्षेपात् नाम अर्थापत्तिप्रमाणेन कर्मत्वं गवीयं गोत्वनिष्ठकर्मतावत् आनयनं गोवृत्तिकर्मताकं गोत्ववृत्तिकर्मताकत्वात् इत्याद्यनुमानसाम्राज्यात् आनयनं गोवृत्तिकर्मताकम् इति बोधः वा अथवा न आदौ कर्मत्वं गवीयं गोत्वनिष्ठकर्मतात्वात् कर्मत्वं गवीयम् इति तत्र बोधः जायते पक्षः कः कर्मत्वं साध्यं किं गवीयत्वं साध्यं गोसम्बन्धि निष्ठत्वसम्बन्धेन गोसम्बन्धि हेतुः कः गोत्वनिष्ठकर्मताकत्वात् इति हेतुः गोत्वे यस्मात् कर्मत्वमस्ति स्वाश्रयनिरूपितवृत्तित्वसम्बन्धेन तस्मात् कर्मत्वं गवीयम् इति तत्र अनुमितिः जायते तदुत्तरम् आनयनं गोवृत्तिकर्मताकम् इति आनयनं पक्षः गोवृत्तिकर्मताकत्वं तत्र साध्यं हेतुः अस्ति गोत्ववृत्तिकर्मताकत्वात् इति अनुमानाभ्यां तत्र किं भवति तादृशबोधः भवति नाम गोवृत्तिकर्मत्वम् इति यः बोधः नाम आनयनं गोकर्मकम् इति यः बोधः एतादृश अनुमानसाम्राज्यात् नाम अनुमानसमूहात् तत्र पार्ष्ठिकः सः बोधः भवति समुदायात् अथवा प्राचुर्यात् अनुमानप्राचुर्यात् अत्र स्थापयामः।